मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं
पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः।
मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः। मम विनाशाय श्रीगणेशाय भालचन्द्राय जितेन्द्रं पार्वतीनन्दनाय श्रीमनोजवाय आदिदेवाय च नमो नमः।